అది నారాయణ కవచం భాగవతమున ఉన్నటువంటి ఈ నారాయణ కవచ పారాయణము అనున్నది మానవునికి సమస్తమైనటువంటి కష్టముల నుండి కడతేర్చి సుఖమైనటువంటి మార్గమును ప్రసాదించును శ్రీమన్నారాయణుని మదియందు నిలిపి ఈ నారాయణ కవచమును పారాయణ చేయి వారికి ఇహపరములు పూర్తిగా సిద్ధించును స్వస్తి ఓం నమో నారాయణాయ ఓం నమో భగవతే వాసుదేవాయ విష్ణవే నమ ఫట్ इत्यस्त्राय फट् भूर्भुवस्सुवरोमिति दिग्बन्धः इत्यात्मानं परं ध्यायेध्येयं षट्चक्तिभिर्युतं विद्यातेजस्तपो मूर्तिमिमं मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान्मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारि चर्मासि गदेषु चापपाशान् दधानोष्ट जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटु मनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः विमुञ्चतो यस्य महाट्टहासं दिशो गर्भाः रक्षत्वसौमाध्वनियज्ञकल्पस्वतंष्ट्रयोर्नीतधरोवराः रामोद्रिकूटेश्वधविप्रवासे सलक्ष्मणो व्याद्भरताग्रजो मां मामुग्रधर्मादखिला पातु नरश्च हासात् दत्तस्त्वयोगादधयोगनाथः पायाद्गणेशः कपिलः कर्मबन्धनात् सनत्कुमारो कामदेवाद् दयाश्च मूर्तिः पतिदेवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कुर्मो हरिर्मां निरयाद धन्वन्तरिर्भगवान्पात्वपध्याद्वन्द्वाद्भयाद् निर्जितात्मा यज्ञश्च लोकादवताज्जनान्ताद्बलोद्गणात्क्रोधवशादयीन्द्रः द्वैपायनो भगवानप्रबोधाद्बुद्धस्तु पाषण्डगणात्प्रमादात् कल्किः कले कालमलात्प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्याद्गोविन्द आसङ्गममात्तवेणुः नारायणः प्राण्ण उदात्तशक्तिर्मध्यन्दिने विष्णुरीन्द्रपाणिः देवोपराह्णे मधु अग्रधन्वा सायं त्रिधामावतु माधवो माम् दोषे हृषी केशुतार्थरात्रे निसीधयेकोपतु पद्मनाभः श्रीवत्सधामा पररात्रयीसः प्रत्यूष ईशोऽसि धरो जनार्दनः दामोदरो व्याधनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमिभ्रमत्समन्ताद्भगवत्प्रयुक्तम् दन्धग्धि दंधक्दि दन्धग्ध्यरिसैन्युमासु कक्षं यथा वातसको हुता सह गदेशनिस्पर्शनविस्फुलिङ्गे निष्पिण्डि निष्पिण्ड्यजितप्रियासी कूष्माण्डवैनायकयक्षरक्षो भूतग्रहांश्चूर्णयचूर्णयारीन् या त्वं यातु धनप्रमथप्रेत्तमातृपिसा च विप्रग्रहघोरदृष्टीन् दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयां त्वं तिग्मदारासि आसि परारिसैन्यमीशप्रयुक्तो मम छिन्दि छिन्दि चक्षूंसि शर्मं शतचन्द्रचादयद्विषामघोरां हरपापचक्षुषां यन्नो भयं ग्रहेभ्यो भूत्केतुभ्योऽनृभ्य एव च सरीसृपेभ्यो दंष्टिभ्यो भूतेभ्यो घेभ्य एव च सर्वाण्येतानि भगवन्नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन्ये श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्चन्दोमयप्रभुः रक्षत्वसे चकृच्छ्रेभ्यो विश्वक्सेनस्य वाहनम् सर्वापद्यो हरेर्नामरूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसत्ययत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः भूषणायुधलिङ्गाख्या धत्ते शक्ती स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैस्वरूपैर्नः सदा सर्वत्र सर्वगहन् विदिक्षुदिक्षुर्ध्वमनः समन्तादन्तर्बहिर्भगवान्नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ विष्णवे नमः ॐ विष्णवे नमः ॐ विष्णवे नमः